वृत्व प्रकरण चलति तत्र नश्चव्यप्रसान इदं सूत्रं द्रष्टव्यमस्ति नः छवि अप्रसान नः इति षष्ठ्यन्तं नकारस्य रुः इति अनुवर्तते नः इति अस्माकम् इति नकारस्य अनेन सूत्रेण नकारस्य स्थाने ऋत्वं विधीयते पदस्य इति अनुवृत्तिरस्ति अतः पदान्तस्य नकारस्य ऋत्वं विधीयते कदा छवि छव् इति प्रत्याहारः छ ठ थ च ट त षड् अक्षराणि छव् एतेषु अक्षरेषु परतः तत्रापि विशिष्य पूर्वसूत्रात् अमि इति अनुवर्तनीयम् अमि छवि इत्युक्ते अम् परकः छव् अत्र निमित्तम् इत्युक्ते नकारः पदान्तनकारः ततः परं छव् ततः परम् अम् एवं वर्तते चेत् नकारस्य स्थाने रुत्वं भवति रुः आदेशः भवति इदानीम् उक्तः यः विधिः सः प्रशान् शब्दस्य न भवति अप्रशान् इदानीम् उक्तो विषयः प्रशान् इत्यत्र नास्ति नश्चवि अप्रशान् अर्थः अवगतः उदाहरणे योजनं करणीयं किमपि भवतु फलवान् तरुः फलवान् नकारः अस्ति पदान्तः नकारः अस्ति तरुः तकारः छव् ततः परो वर्णः कः वर्तते अ अं वर्तते तर्हि इदानीं फलवान् इत्यत्र नकारस्य स्थाने रु आदेशः भवेत् फलवार् तरु रुत्वं जातं चेत् तर्हि तत्र विधिद्वयमस्ति अत्रानुनासिकपूर्वस्य तु वा अनुनासिकात् पर्वनुस्वारः फलवा इत्यत्र वकारोत्तर आकारस्य अनुनासिकः आकारः आदेशो भवेत् इति एकः पक्षः तदभावपक्षे तत्र एकः अनुस्वारः आगमः भवेत् इदानीं रेफस्य विसर्गः धरवसानयोर्विसर्जनीयः ऋत्वं विसर्गः तस्य पुनः विसर्जनीयस्य सः खरि विसर्जनीयस्य स स्यात् तेन पुनः सकारः एव भवति विसर्जनीयस्य स्थाने तर्हि किं जातं फलवांस्तरुः फलवांस्तरुः जातम् अत्र फलवान् इति वर्तते छव् नास्ति अन्यः कोऽपि वर्णः भवतु वृक्षः फलवान् वृक्षः किमपि नास्ति अत्र छव् नास्ति अतः अत्र अयं विधिः न प्रवृत्तः छव् वर्तते परन्तु ततः परम् अम् नास्ति एवमपि सम्भवति अम् परे छवि इति उक्तम् अम् नास्ति अम् नाम न्यमगणनं यव अच् सर्वः अस्ति हयवरट् लण् न्यमगणनं इतः परम् अन्यः कोऽपि वर्णः स्वीक्रियतां धबनि खडगसु जबगडगसु किमपि अस्तु ज इत्युक्ते छव् न भवति एवं भवतु बलवान् सरुः सरुः इति तत्र तकारः वर्तते अग्रे सकारः अस्ति
सकारः छौ भवति परन्तु सकारः अम् न भवति बलवान् इति नकारस्तु वर्तते अत्र न भवति अतः सर्वम् आवश्यकं परन्तु प्रशान् शब्दे इदं न प्रवर्तते प्रशान् तनोति प्रशान्तनोति प्रशान् प्रशाम् इति मकारान्तशब्दः शब्दस्तु मकारान्तः तस्य नकारादेशो भवति मोनो धातोः तेन प्रशान् प्रशामौ प्रशामः विचित्रशब्दः एवं भवति तत्र प्रशान् तनोति तत्र गन्न भवति अन्यत्र सर्वत्र भवति विद्वान् तनोति विद्वांस् तनोति विषवान् विषवान् सप्तः तावदेव तत्र छौ नास्ति छ ठ थ छ इत्यत्रापि छत्रं ततः प्राक् किञ्चित् स्वीक्रियतां यत्र नकारः अस्ति धनवान् छत्रम् अग्रे पदान्वयः भवति परन्तु तत्र छकारयोगः अस्ति इति कृत्वा सकारस्य स्तुत्वम् अपि भवति धनवांश्छत्रम् धनवांश्छत्रं बिभर्ति किमपि अस्ति नश्चव्यप्रशा इदं जानामि पादगतसङ्ख्या वा पदे अस्ति इति वयं जानीमः इतः परम् अग्रिमं सूत्रं भवति छान्दसं सूत्रं नाम इदानीम् अष्टमं सूत्रम् तत् उदाहरणं भवति उभयथर्क्षु सूत्रं भवति उभयथर्क्षु नाम अम्परे छवि नकारान्तस्य पदस्य ऋत्वं यद् विधीयते तत् भवति न भवति इति उभयथा भवति ऋक्षु भवति कुत्रचित् भवति कुत्रचित् न भवति तर्हि विकल्पः उभयथा इति पदेन विकल्पः सूत्रार्थः भवेत् अम्परे छवि नकारान्तस्य पदस्य ऋत्वं वा स्यात् छन्दसि छन्दसि इति नोक्तं ऋक्षु ऋचि शृण्वन्ति तत्र उदाहरणं यत्र भवति तत्र पशूंस्तांश्चक्रे पशून् तान् चक्रे पशुभिस्ताभिश्चक्रे इति वर्तते तत्र अनेन सूत्रेण रूपं जातमस्ति अतः अन्यत् सर्वं कार्यं जातं पशूंस्तांश्चक्रे तद्विनापि कुत्रचित् भवितुमर्हति पशून् तान् इत्यपि भवितुमर्हति अत्र नास्ति तद् प्रातिशाख्ये एव अत्र पाणिनिना विशिष्य अस्मिन् वेदे अयं नियमः इति नैव सङ्गृहीतः सर्ववेदसाधारणाः नियमाः एव सङ्गृहीताः तत्र यजुर्वेदे तत्र गकारः एकः योज्यते तदर्थं शिक्षावचनम् नवं सूत्रं वर्तते दीर्घादाटि समानपादे इदमपि छान्दसं सूत्रम् पूर्वोक्तः एव विषयः स्वीकर्तव्यः नश्छवि आमि इत्यस्य स्थाने अटि इति करणीयं छवि इत्यपि नास्ति अटि इत्येव परन्तु नकारस्य विशेषणं दीर्घात् परः नकारः न
सः नकारः यदि दीर्घात् परो वर्तते तदा तस्मात् अटि परे अट् प्रत्याहारस्थवर्णः परतः अस्ति चेत् तर्हि विकल्पेन रुत्वं भवति उभयथा इति अनुवर्तते परन्तु अयं नकारः ततः परं यः अट् अड् अट् प्रत्याहारस्थवर्णः उभौ एकस्मिन् एव पादे भवेत् तत्र रिचि पादः भवति खलु पादव्यवस्था तत्र एकस्मिन् पादे एव यदि इदं द्वयम् आगच्छति नकारः तदुत्तरम् अड् वर्णः आगच्छति चेत् तदानीं नकारस्य स्थाने रुत्वं भवति विकल्पेन पादान्ते चेत् न भवति उदाहरणं महाम् इन्द्रो य ओजसा महागुम् इन्द्रो य ओजसा महागुम् इन्द्रः महान् इन्द्रः लोके इदं न भवति लोके तु महान् इन्द्रः इत्येव परन्तु महान् इति दीर्घात् परम् अयं नकारः अस्ति इन्द्रः इति अट् प्रत्याहारस्थवर्णः भवति पादभेदः नास्ति एकस्मिन्नेव पादे वर्तते अतः नकारस्य ऋत्वं पूर्वोक्तरीत्या अनुस्वारः अनुनासिकः इत्यादिकं तत्र महागुम् इन्द्रः तत्र रेफस्य यः विसर्गः तस्य विसर्गस्य सूत्रम् आगमिष्यति वक्ष्यमाणसूत्रेण भो भगो अघो अपूर्वस्य योषि इति यत्वम् अनन्तरं लोपः लोपशाकल्पस्य लोपः भवति अतः अनुस्वारमात्रं दृश्यते महागुम् इन्द्रः वैकल्पिकम् एवञ्च यदा ऋत्वं नास्ति तस्मिन् पक्षे महान् इन्द्रः इत्येव महान् इन्द्रः इत्यपि न वेदे तत् न प्रदर्शयितुं शक्यते लोपः दृश्यते परन्तु लोपः वैकल्पिकः महार्न महार् इति न महार् रेफात् पूर्वमेव अयम् अनुस्वारः भवति रेफस्य विषये मया उक्तं रेफस्य लोपो भवति यकारः लोपः तर्हि अनुस्वारसहितं रूपं महाम् इन्द्रो यवोजसः यजुर्वेदे चेत् महागुम् इति भवति पादभेदः अस्ति चेत् इदं न प्रवर्तते तस्य उदाहरणं तत्र किमपि अस्ति वा तत्तु तत्र न जातम् इति विकल्पः इति कृत्वा यत्र न जातं तस्य उदाहरणं समानपादे किम् इति अस्ति वा दीर्घात् परः नकारः पादान्ते तु भवितुम् अर्हति यत्र देवान् इत्यत्र पादसमाप्तिः उत्तरपादः अट अट् प्रत्याहारस्थवर्णेन आरभ्यते तस्मिन् स्थले स्नफले उदाहरणम् अन्वेषणे लब्धुं शक्यते समानपादे इति किमर्थम् इत्युक्ते भिन्नपादे मा भवतु hmm?
लब्धुं शक्यते पूर्वपादः प्रथमपादः नकारान्तः तिष्ठति उत्तरपादे वर्णः एवम् अट् प्रत्याहारस्य वर्णः अस्ति तर्हि तत्र एवं नास्ति वेदे यथा छान्दसंस्कृते एवं रुचिः अपि पादः भवति पादविभागः अनन्तरम् इदं दशमं सूत्रं नृन् पे नृन् इति शब्दः स्वीक्रियतां नृ नृशब्दस्य द्वितीया बहुवचनं भवति नृन् ना नरौ नरः नरं नरौ नृन् इति भवति अयं शब्दः एव स्वीकार्यः एतस्मात् परतः यदि पकारः अस्ति पकारादिः पकारादिपदं किञ्चित् प्रयुज्यते तदा नृन् इति नकारस्य उत्तमं स्यात् विकल्पेन उभयथा इति वर्तते अनुवर्तते अतः इदं ऋत्वमपि विकल्पेन भवति उदाहरणं नृन् पाति नृन् पातीति नृपः इति उच्यते खलु अत्र छन्दसि इति नापेक्षते नृन् पाति अत्र नृन् इति नकारः अस्ति अग्रे पाति इति पकारः अस्ति तत्र नकारस्य ऋत्वं भवेत् ऋत्वं तत्पूर्वं ऋकारस्य अनुनासिकत्वम् अनुस्वार आगमः इति रूपद्वयं ऋत्वेन सम्पन्नस्य रेफस्य विसर्गः तस्य विसर्गस्य उपोः कह्पौ च इति पकारकरकत्वात् उपध्मानीयोपि विकल्पेन भवति क्लिष्टं वर्तते परन्तु रूपं सिद्ध्यति स्वतवान् पायौ अत्र गृन्ते इति सूत्रं उभयलोकवेदसाधारणम् इति मत्वा व्याख्यातं परन्तु प्रक्रियासर्वस्वम् इति यः ग्रन्थः अस्ति नारायणभट्टपादैः कृतः तत्र इदं सूत्रमपि छान्दसूत्रे एव स्वीकृतमस्ति अग्रेपि तथैव वर्तते स्वतवान् पायौ स्वतवान् इति शब्दे यः नकारः अस्ति ततः परं पायुः इति शब्दः आयाति चेत् तदानीं तत्रापि ऋत्वं भवति ऋत्वे पूर्वस्य अनुनासिकत्वम् अनुस्वारागमः एतद्वयम् उदाहरणं भुवस्तस्य स्वतवां पायुरग्ने वैदिकमेव उदाहरणं लोके नैव लब्धुं शक्यते स्वतवान् इति कोऽपि शब्दः नास्ति एतावन्ति सूत्राणि छान्दसानि अनन्तरं लौकिकमिदं कान् आम्रेणिते कान् इति भवति कः कौ के कं कौ कान् तत्र कान् इत्येतत् यदा आम्रेणितं भवति कान् कान् इति भवति खलु यदा कान् कान् इति भवति तर्हि पूर्वं यः कान् वर्तते तत्र नकारस्य ऋतुं स्यात् अश्वमेधयागे दशरथः कान् कान् आहूतवान् कान् कान् कांस् कान् तत्र कान् शब्दे परे पूर्वकान् शब्दस्य नकारस्य ऋत्वं कार् कान् इति जातं
कार इति तत्र का इति आकारस्य अनुनासिकत्वं अथवा तदुत्तरं अनुस्वारागमः अस्य रेफस्य विसर्गः विसर्गोत्तरं संभुङ्कानां सो वक्तव्यः इति नित्यं सकारः अन्यथा कदाचित् जिह्वामूलीयं मूलीयमपि स्यात् अथवा विसर्गोपि स्यात् पाक्षिकः तत्सर्वं न सकार एव सम्पुङ्कानां सो वक्तव्यः तानि इत्यत्र तस्य यः रुः वर्तते तस्य विसर्गस्य अवश्यं सकारः आगच्छति तेन कांस् कान् इदमेव रुः इदं लोकवेदसाधारणम् ऋत्वप्रकरणं समाप्तं ऋत्वं कुत्र भवति इति इदं समाप्तम् इतः परं घलोपविषये एकं सूत्रम् अस्य सूत्रस्य उदाहरणानि पूर्वमेव गतानि सूत्रम् अस्माभिः उपयुक्तं सूत्रक्रमस्तु इदानीमेव आगच्छति ढोढे लोपः ढः ढे लोपः ढस्य ढे परे लोपस्य यदि ढकारद्वयम् आयाति तर्हि पूर्वढकारस्य लोपो भवति एवं यदा लोपो भवति तदा पूर्वढकारात् पूर्वः यः अन्य तस्य दीर्घोऽपि भवति ढ्रलोपे पूर्वस्य दीर्घो नः उदाहरणं लीढः गूढः लिह् धातुः त त इति प्रत्ययः लिह् त हकारस्य ओढः इति ढत्वं लिड् इति वर्तते इदानीं टवर्गयोगात् ततः पूर्वमेव इदमपि भवति झषस्तथोर्धोधः झषः परः यः तकारः थकारो वा तस्य स्थाने धकारादेशः तर्हि त इत्येतत् ध इति भवति ततः परं श्रुत्वं क्रियताम् एतत् श्रुत्वं बहु अन्ते वर्तते असिद्धकाण्डे अतः पश्चादेव कर्तव्यं लिड्ढ इति भवेत् लिड्ढ ढकारद्वयमागतं पूर्वढकारस्य अनेन लोपः ढोढे लोपः पूर्वढकारस्य लोपे सति ततः प्राक् लि इति इकारः यः अस्ति तस्य दीर्घो भवति ढलोपे पूर्वस्य दीर्घो ली तर्हि लीढ लीढशब्दः एवं गूढः इत्यादि गुह् बहु सम्वर्णे गुह् धातुः अस्ति तत्रापि एवं धत्वं तस्यापि धत्वं धत्व धत्व ष्टुत्व ढलोपा क्रमेण ढलोपे कृते दीर्घो एतत् समानम् अन्यदपि सूत्रं रोरि लोपः घोढे लोपः रोरे लोपः रेफस्य रेफे परेपि लोपः भवति अत्रापि पूर्वरेफात् पूर्वः यः अण् वर्तते तस्य दीर्घो पुनर् इति अव्ययं पुनः इति उच्यते खलु तत् पुनर् इति रेफान्तम् अव्ययं ततः परं रमते पुनर्रमते रेफद्वयमस्ति पूर्वरेफस्य अनेन लोपः ततः पूर्वं पुनः इति आकारः अस्ति तस्य दीर्घः पुना रमते पुना रमते हरिर्रम्यः हरीरम्यः इत्यादि उदाहरणम्